निगमाय सुकर्मबोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने वागीशाद्या सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्यात् स्युः तन्नमामि गजाननम्। श्री गुरु गणेश सरस्वतीभ्यो नमः। अद्य वयं पूर्वमीमांसा शास्त्रस्य सामान्य परिचयं प्राप्तुं किञ्चित् प्रयत्नं कुर्मः। पूर्वमीमांसा शास्त्रं भगवता जैमिनिना प्रणीतं। शास्त्रस्य अस्य सूत्रकारः भवति भगवान् जैमिनिः। अस्य शास्त्रस्य भाष्यकारः भवति शबरमुनिः। एवं शास्त्रस्य वार्तिककारः भवति कुमारलभट्ट आचार्यः। मीमांसाशास्त्रे भगवता जैमिनिना 12 अध्यायेषु 12 लक्षणी इति उच्यते। अत्र लक्षणशब्दः अध्यायवाचकः। 12 लक्षण्यां 12 पदार्थाः निरूपिताः सन्ति। तेषां पदार्थानां विवरणम् एकस्मिन् श्लोके एव भगवता जैमिनिना प्रदर्शितं वर्तते। धर्मो 12 लक्षण्या युत्पाद्यस्तत्र लक्षणैः प्रमाणभेदशेषत्व प्रयुक्तिक्रमसंज्ञकाः अधिकारो अतिदेशश्च सामान्येन विशेषतः ऊहो बाधश्च तन्त्रञ्च प्रसंगाश्चोदिताः क्रमात् इति। तत्र प्रथमाध्याये प्रमाणविचारः, द्वितीयाध्याये भेदविचारः, कर्मभेदविचारः, तृतीयाध्याये शेषशेषीभावविचारः, अंगांगीभावविचारः, चतुर्थाध्याये प्रयुक्तिविचारः, प्रयोज्य प्रयोजकभावविचारः, पंचमाध्याये वेदविहितकर्मानुष्ठानक्रमविचारः, अनुष्ठानक्रमविचारः। एवं षष्ठाध्याये वेदोक्तकर्मानुष्ठाने अधिकारः कस्य अस्ति इत्यस्मिन् विषये विचारः कृतः। सप्तमाध्याये सामान्य अतिदेशविचारः, अष्टमाध्याये विशेष अतिदेशविचारः, एवं नवमाध्याये ऊहविचारः, अनन्तरं दशमाध्याये वादविचारः, एकादशाध्याये तन्त्रविचारः, एवं द्वादशाध्याये प्रसंगविचारः इति प्रमाणमारभ्य प्रसंगान्तं 12 पदार्थाः निरूपिताः सन्ति। इदानीं पूर्वमीमांसा शास्त्रं तु वेदस्य पूर्वभागम् उद्दिश्य प्रवृत्तमस्ति। मंत्रब्राह्मण उभयात्मकोऽयं वेदः इति आपस्तम्भ सूत्रकारः वदति। तत्र वेदे प्रत्येकस्मिन् वेदेपि 4 भागाः सन्ति। तत्र भवन्तः जानन्ति संहिताभागः, ब्राह्मणभागः, अनन्तरम् अरण्यकभागः, अनन्तरम् उपनिषद्भागः। तत्र वेदस्य पूर्वभागः इति संहिता, ब्राह्मण, आरण्यक एतेषां तावत् वेदस्य पूर्वभागत्वम् इति स्वीक्रियते। अनन्तरम् अन्तिमं भवति उपनिषद्भागः, तस्य तावत् वेदस्य उत्तरभागत्वम् इत्यपि स्वीक्रियते। वेदस्य पूर्वभागे कर्मविचारः अस्ति। अर्थात् आधानम् आरभ्य पुरुषमेधान्तं श्रौतकर्मणां विचारः तत्र
संबद्ध मंत्राः पठिताः सन्ति। कर्मापि श्रौतस्मार्तभेदेन अनेके विधाः। तत्र वैदिककर्म इति वदामः चेत् विशिष्य मीमांसाशास्त्रे श्रौतकर्मणां विचारः एव प्रतिपादितः अस्ति। तत्र श्रौतकर्मानुष्ठानसम्बद्धविचारः वेदस्य पूर्वभागे अस्ति इत्यतः पूर्वभागे कर्मकाण्डविचारः, वेदस्य पूर्वभागः कर्मसिद्धान्तविचारः, श्रौतकर्मणाम् अनुष्ठानविचारः विशिष्य पूर्वभागे प्रतिपादितः अस्ति। अतः वेदोक्तकर्मणाम् अनुष्ठान अवसरे श्रौतकर्मणाम् अनुष्ठान अवसरे यत्र कुत्रापि सन्देहः संदिग्धता याज्ञिकैः अनुभूयते चेत् तस्मिन् अवसरे विशिष्य मीमांसाशास्त्रसिद्धान्ताः उपयुक्ताः भवन्ति। वेदवाक्यार्थनिर्णयार्थं वेदतात्पर्यप्रतिपादनार्थं विशिष्य मीमांसाशास्त्रस्य प्रयासः प्रयत्नः विहितः शास्त्रकारैः प्रतिपादितः वर्तते। अतः वेदस्य पूर्वभागमुद्दिश्य प्रवृत्तत्वात् अस्य तावत् पूर्वमीमांसा इति तत्र व्यवहारः लोके विशिष्य अस्माभिः श्रूयते। तत्र वेदस्य उत्तरभागः अस्ति, वेदस्य अन्तभागः अस्ति, स एव भागः ज्ञानभागः इति उच्यते। यतोहि उपनिषत् मध्ये सर्वत्र ज्ञानविचारः अस्ति, अतः ज्ञानकाण्डः इत्यपि नाम। वेदस्य उत्तरभागम् उद्दिश्य प्रवृत्ता अस्ति उत्तरमीमांसा। अतः तत्र वेदान्त इत्यपि अस्य अभिधानम् इदानीम् अस्माभिः श्रोतुं शक्यते। अतः पूर्व उत्तरभागेन विभक्ता मीमांसा विषयेपि पूर्वभागे कर्ममुद्दिश्य कर्मणाम् अनुष्ठानमुद्दिश्य अनन्तरम् उत्तरभागे च ज्ञानमुद्दिश्य च प्रवर्तते इत्यतः कर्ममीमांसा एवं ज्ञानमीमांसा पूर्वभागः पूर्वमीमांसा उत्तरभागः उत्तरमीमांसा इति शब्देन व्यवहारे सर्वत्र शास्त्रकारैः अङ्गीकृतः वर्तते। इदानीं मीमांसा इति शब्दस्य तावत् सामान्य अर्थः अस्माभिः ज्ञातव्यः। मीमांसा शब्दस्य अर्थः भवति विचारम् इत्यर्थः। विचारार्थकोऽयं मीमांसा शब्दः। विचार इत्युक्तेपि कस्य विचारः? इदानीं लोके वार्तालापः भवति खलु, तादृशः विचारः वा, गृहस्य विचारः वा, ग्रामस्य विचारः वा, अथवा स्वकीयं विचारो वा इति अस्माभिः चिन्त्यते चेत् तथा अत्र नास्ति। तत्र विचारः तु पूजितविचारः। तदर्थमेव पूजितविचारवचनोऽयं मीमांसा शब्दः इति तत्र वाचस्पतिमिश्रैः अभिहितं वर्तते। पूजितविचारः इत्युक्ते वेदस्तु पूजितः वैदिकविचारः, वेदसम्बद्धविचारः। अस्मिन् शास्त्रे वैदिकवाक्यानां वेदवाक्यानाम् एव विचारः प्रवर्तते इति अस्माभिः ज्ञातव्यं भवति। अत्र विचारपदः माने इत्यस्मात् धातुना निष्पन्नोऽयं मीमांसा शब्दः सन् प्रत्यययोगे मानेर्जिज्ञासायाम् इत्यनेन वार्तिकेन जिज्ञासान्ते सन् प्रत्यययोगे एव निष्पन्नः वेदवाक्यार्थविचाररूपः मीमांसा शब्दः।
इति मीमांसाशब्दस्य व्युत्पत्त्यर्थम् अस्माभिः ज्ञातव्यं भवति। एवं मीमांसाशास्त्रे यस्मिन् कस्मिन्नपि शास्त्रे भवतु, यस्य कस्यापि कर्मणः भवतु, तत्र अवश्यं प्रयोजनं, सम्बन्धम् इत्यादिकम् अस्माभिः वक्तव्यं भवति। नो चेत् शास्त्रस्य वा कर्मणः वा तत्र अनुष्ठाने ज्ञाने च प्रवृत्तिः न उत्पद्यते। तदर्थं विशिष्य अस्माभिः ज्ञातव्यं, तत्र आचार्यैः कुमारलभट्टैः श्लोकवार्तिकग्रन्थे अयं विचारः निरूपितः वर्तते। अथातो धर्मजिज्ञासा सूत्रमाद्यमिदं कृतं धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम्। अर्थात् भाट्टपादैः कुमारलैः श्लोकवार्तिकस्य आरम्भे श्लोके एवं प्रतिपादितं वर्तते यत् अथातो धर्मजिज्ञासा सूत्रमाद्यमिदं कृतं। मीमांसाशास्त्रारम्भप्रतिज्ञासूत्रम् इति अथातो धर्मजिज्ञासा इत्यनेन सूत्रेण मीमांसाशास्त्रस्य आरम्भः जातः। अनेन ज्ञायते तस्मिन् शास्त्रे धर्माधर्मनिरूपणमेव विषयः इति। तर्हि किं प्रयोजनम् अध्ययनेन इत्युक्ते धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम्। धर्माख्यं विषयं, धर्माधर्मज्ञानम् एव शास्त्राध्ययनस्य प्रयोजनं भवति। तर्हि कः अधिकारी? अनुबन्धचतुष्टयम् इत्युक्ते विषयः, प्रयोजनम्, अधिकारी एवं सम्बन्धः इति चतुर्णां तावत् तत्र अस्माभिः प्रतिपादनं कर्तव्यं भवति। अन्यथा ग्रन्थस्य अध्ययनविषये वा शास्त्रस्य ज्ञानविषये वा प्रवृत्तिः न उत्पद्यते। अतः तत्र विषयनिरूपणम् अस्माभिः क्रियते चेत् समग्रे मीमांसाशास्त्रे 12 पदार्थाः ये सन्ति तैः कः विचारः प्रतिपादितः इत्युक्ते 12 लक्षण्यां धर्माधर्मः निरूपितः। धर्माधर्मयोः निरूपणं कृतमस्ति। धर्माधर्मज्ञानमेव अस्य शास्त्रस्य अध्ययनस्य प्रयोजनम्। अधिकारी भवति यः अधीतवेदवेदाङ्गः। यतोहि वेदाध्ययनानन्तरमेव अधीतस्य वेदस्य अधीतवेदवाक्यानां तावत् तात्पर्यार्थनिर्णये सामर्थ्यं सिद्ध्यति। अतः अधीतवेदवेदाङ्ग एव अधिकारी भवति। सम्बन्धस्तु साध्यसाधनारूपसम्बन्धो वा प्रतिपाद्यप्रतिपादकभावरूपसम्बन्धो वा वक्तुं शक्यते। यतोहि शास्त्रं साधनं, तत्र प्रतिपादितः विषयः साध्यः। एवं तत्र शास्त्रस्य आरम्भे एव अनुबन्धचतुष्टयम् इति चतुर्णां विवरणं कृतमस्ति। मीमांसाशास्त्रं तु न इदानीन्तनं, मीमांसाशास्त्रस्य प्राचीनता विद्यते। यतोहि अस्माभिः ज्ञातुं शक्यते तत्र श्लोकवार्तिकग्रन्थे एव विशिष्य उक्तमस्ति। ब्रह्मा प्रजापतये मीमांसां प्रोवाच सोऽपि इन्द्राय सोऽप्यादित्याय स च वसिष्ठाय सोऽपि पराशराय पराशरः कृष्णद्वैपायनाय सोऽपि जैमिनये। एवं परंपरा, प्राचीन परंपरा। ब्रह्मा प्रजापतये, ब्रह्मण एव उगमः जातः। प्रवचन परंपरा एवं रूपेण अस्ति। ब्रह्मण आरभ्य जैमीयन्तं तावत् अनेके तत्र ऋषयः मुनयः तपस्विनः कार्यरताः शास्त्रस्य तावत् अवतरणाय। अतः तत्र
अस्माभिः बादरायणः अथवा कृष्णद्वैपायनः तत्र जैमिनेः कृते उपदेशं कृतवान् अस्ति। अनन्तरं सूत्ररूपेण जैमिनीशास्त्रम् आगतं। जैमिनीयसूत्रम् इति यथा पाणिनीयसूत्रम् इत्यादिकं व्याकरणादिषु उच्यते तद्वत् जैमिनीसूत्रं सूत्रकारस्तु जैमिनिः इति उच्यते। सूत्रस्य लक्षणं भवन्तः जानन्ति। अल्पाक्षरम् असन्निग्धं सारवत् विश्वतोमुखम् अस्तोमम् अनवद्यञ्च सूत्रं सूत्रपदो विदुः इति। सूत्र निरूपणानन्तरं सूत्रस्योपरि भाष्यमागच्छति। तत्र भाष्यस्यापि विवरणं भवद्भिः ज्ञातः एव वर्तते। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति। भाष्यानन्तरं पुनः वार्तिकम् इति सर्वत्र सर्वेषु शास्त्रेषु अपि एवमेव तत्र प्रक्रिया वर्तते। वार्तिकं विद्यते। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञो मनीषिणः। एवं क्रमेण शैली तत्र प्रतिपादिता वर्तते। तत्र प्राचीनाः मीमांसकाः पार्थसारथिमिश्रादयः बहवः सन्ति। नवीनाः अपि खण्डदेवप्रभृतयः बहवः मीमांसकाः सन्ति। अतः मीमांसाशास्त्रं समृद्धं बहुभिः ग्रन्थैः अलङ्कृतं वर्तते। वास्तविकरूपेण मीमांसाशास्त्रे अनेके संदिग्धाः विचाराः संदिग्धवाक्यानाम् अर्थनिर्णयः अनेकैः सिद्धान्तैः तत्र ग्रन्थकारैः प्रतिपादितं वर्तते। यतोहि मीमांसाशास्त्रं तावत् वेदपरिरक्षणार्थमागतं। वेदस्य तावत् परमप्रमाणत्वं मीमांसकैः अङ्गीकृतमस्ति। अतः एव प्रथमाध्याये एव प्रमाणविचारः निरूपितः। प्रमाणाध्यायः इति। तत्र प्रमाणं विना प्रमेयसिद्धिः न भवति। मानादीना मेयसिद्धिः इति उच्यते। अतः प्रमाणाध्याये सर्वेषां तावत् प्रामाण्यं प्रथमं निर्णयं कर्तव्यम्, अङ्गीकर्तव्यम्। अनन्तरमेव प्रमेयरूपस्य धर्मस्य विचारं कर्तुं शक्यते इति आशयः तत्र शास्त्रकाराणाम् अस्ति। अतः प्रथमाध्याये विद्यर्थवाद मंत्र स्मृत्याचार नामधेय वाक्यशेष सामर्थ्यादीनां धर्मे प्रमाणानि एतानि अष्टौ धर्मे प्रमाणानि इति विशिष्य तेषां प्रामाण्यम् उपस्थापितम्। तत्र प्रसंगात् प्रथमाध्यायस्य प्रथमपादे एव विशिष्य वेदस्य स्वतः प्रामाण्यं स्थापितम्। धर्मलक्षणं निरूप्य अलौकिके धर्मे किं प्रमाणं प्रत्यक्षं प्रमाणं भवति वा अनुमानं प्रमाणं भवति वा इत्येवं प्रकारेण जिज्ञासां विधाय अन्ततो गत्वा अलौकिके धर्मे चोदना प्रमाणं चोदना नाम विधायकं वाक्यं पुरुषस्य प्रवर्तकं निवर्तकं वाक्यं चोदना इति चोदना शब्दार्थः विवृतः। शब्दरूपस्य वेदस्य वेद एव प्रमाणम् इत्यर्थः। अनन्तरं पुनः आक्षेपादिकं शास्त्रकारैः अन्यैः कृतं वर्तते। स च शब्दः नित्यो वा अनित्यो वा इत्यस्मिन् विषये। तत्र प्रसङ्गात् शब्दस्य नित्यत्वं प्रथमं वर्णस्य नित्यत्वं अनन्तरं शब्दस्य नित्यत्वं अनन्तरं शब्दार्थयोः सम्बन्धः नित्यः अनन्तरं शब्दार्थज्ञानेन वाक्यार्थज्ञानं भवति इति तत्र औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः तस्य ज्ञानम् उपदेशः अव्यतिरेकश्च अनुपलभते अर्थे तत्प्रमाणं बादरायणस्य अनपेक्षितत्वात्
इत्यनेन सूत्रेण औत्पत्तिकसूत्रम् इति सूत्रेण तावत् विशिष्य तत्र शब्दार्थयोः सम्बन्धस्यापि नित्यत्वम् उपस्थापितं वर्तते। अनन्तरं पुनः विशिष्य तत्र सन्देहः प्रकट्यते पूर्वपक्षिभिः अन्यैः, वेदः पौरुषेयो वा अपौरुषेयो वा। तत्र पौरुषेयत्वं केचन वदन्ति, यतोहि तत्र पुरुषस्य तावत् पुरुषाख्या वेदाश्चैके सन्निकर्षं पुरुषाख्या इत्यनेन हेतुना। यथा काटकं, कौतुमम्, औद्धालकम् इत्यादि तत्र युत्पत्तिद्वारा, शब्दयुत्पत्तिद्वारा तत्र आख्या द्वारा पुरुषाख्या, पुरुषस्य तावत् संज्ञा विद्यते इत्यतः तत्र पौरुषेयः वेदः कटेन रचितः अथवा औद्धालकेन रचितः, एवं प्रकारेण तत्र विवरणम् आरम्भे यच्छन्ति। तस्यैव निवारणम् आख्या प्रवचनात्, प्रवचननिमित्ता आख्या भवति। अर्थात् कटेन रचितम् इत्यर्थः नास्ति, किन्तु कटेन बहुवारं प्रवचनं कृतम् इत्यस्मिन् अर्थे तावत् प्रवचननिमित्ता आख्या इति उक्त्वा तावत् वेदस्य न कोऽपि कर्ता विद्यते, वेदः न पुरुषेण लिखितः, अपौरुषेयं वाक्यं वेदः, वेदः गुरुपरम्परया प्राप्तः, वेदस्याध्ययनं सर्वं गुरुवध्ययनपूर्वकम्, अधुना अध्ययनं यथा वेदाध्ययनं सामान्यं, अधुना अध्ययनं यथा इति क्रमेण तावत् वैदिकपरम्पराद्वारा गुरुः शिष्यं प्रति वदति, शिष्यः पुनः अन्यस्मै वदति, सः एव स्वयं गुरुः अनन्तरं भवति। एवं परम्पराद्वारा एव वेदस्य अनूचारूपेण विच्छित्तिं विना एतावत् पर्यन्तं बहुभिः वर्षैः, बहुभिः शताधिकसहस्रवर्षैः एतस्य तावत् परिरक्षणं गुरुपरम्पराद्वारा एव सम्प्राप्तः वर्तते इति तत्र शास्त्रकारैः सुस्पष्टं निरूपितं वर्तते। अतः अनेके सिद्धान्ताः, मीमांसाशास्त्रीयाः सिद्धान्ताः ये सन्ति, ते सर्वे सिद्धान्ताः अन्यैः दार्शनिकैः अपि अन्येषु शास्त्रेषु उदाहृतः वर्तते। अतः आस्तिकदर्शनेषु अन्यतमं भवति पूर्वमीमांसादर्शनं, पूर्वमीमांसाशास्त्रं। पूर्वमीमांसाशास्त्रस्य अध्ययनेन अनेके विषयाः, वैदिकपरम्परासम्बद्धाः विचाराः, श्रौतकर्मानुष्ठानविचारः, तत्र तत्र सन्देहाः, तेषां निवारणं कर्मानुष्ठानकाले सम्यक् रूपेण कर्मानुष्ठानद्वारा ये तावत् तत्र युक्तानि फलानि विद्यन्ते कर्मणः, तस्य प्राप्तिः भवति इति उक्त्वा विशिष्य मीमांसाशास्त्रस्य अध्ययनं सर्वैः कर्तव्यम् इति भगवतः श्रीवेङ्कटेश्वरस्य अनुग्रहः तत्र भवतु। सः भगवान् वेङ्कटेश्वरः साक्षात् वेदपुरुषः, तस्य आराधनं तावत् अध्ययनेन भवति, न केवलं चिन्तनेन। अतः अध्ययनार्थं, मीमांसाशास्त्रस्य अध्ययनार्थं सर्वेषां तावत् आसक्तिः, तत्र इच्छा भवतु इति भगवते श्रीवेङ्कटेश्वरस्य सान्निध्ये सम्प्राप्य भगवतः अनुग्रहं सर्वेषां कृते भवतु इति इदानीं विरम्यते। पुनः अग्रिमकक्षायाम् इतोपि शास्त्रसम्बद्धाः विचाराः ज्ञातव्याः भवन्ति, यतोहि आस्तिकाः ऐहिक आमुष्मिक सुखफलावाप्तये शास्त्राध्ययनम् अस्माभिः अवश्यं कर्तव्यम् इति उक्त्वा अद्य समापयामः वा? आम्, अद्य समापयामः। इदानीं मङ्गलश्लोकेन अध्ययनम्, अद्यतनस्य अध्ययनं तावत् समापयामः। भवन्तः अपि वदन्तु। निगमाय सुकर्मबोधिने गुणये जैमिनये च सूत्रिणे शबराये च भाष्यकारिणे नमः ईशाय माडिलात्मने।
साध्यास्तु मनसा सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्यासु तन्नमामि गजाननम् नकारञ्च श्रावरं भाष्यकृत्तमं कुमारिलं भट्टपादं च प्रणतोऽस्मि प्रभाकरम्